अथ 35तमं दशकम्। नीतः सुग्रीवमैत्रीं तदनु हनुमता दुन्दुभेकायमुच्चैः क्षिप्त्वाङ्गुष्ठेन भूयो लुलुविथ युगपत्पत्रिणा सप्तसालान् हत्वा सुग्रीवघातोद्यतमतुलबलं वालिनं व्याजवृत्त्या वर्षावेलमनैषीर्विरहतरलितस्त्वं मताङ्गाश्रमान्ते। सुग्रीवेणानुजोक्त्या सभयमभियता व्यूहितां वाहिनीं तां वृक्षाणां वीक्ष्य दिक्षु द्रुतमथ दयिता मार्गणायावनम्राम्। सन्देशं चाङ्गुलीयं पवनसुतकरे प्रादिशो मोदशाली मार्गे मार्गे ममार्गे कपिभिरपि तदा त्वत्प्रिया सप्रयासैः। त्वद्वार्ताकर्णनोद्यद्गुरुदुरुजव सम्पाति वाक्यप्रोत्तीर्णार्णोधिरनन्तर्नगरि जनकजां वीक्ष्य दत्त्वाङ्गुलीयम्। प्रक्षुद्योद्यानमक्षक्षपणचरणसोढबन्धो दशास्यं दृष्ट्वा प्लुष्ट्वा च लङ्कां झटिति स हनुमान् मौलिरत्नं ददौ ते। त्वं सुग्रीवाङ्गदादिप्रबलकपि च मूचक्रविक्रान्तभूमिचक्रोऽभिक्रम्य पारे जलधिनिशि चरेन्द्रानुजाश्रीयमाणः। तत्प्रोक्तां शत्रुवार्तां रहसि निशमयन् प्रार्थना प्रार्थ्यरोषप्रास्ताग्नेयास्त्र तेजस्त्रसदुदधिगिरा लब्धवान् मध्यमार्गम्। कीशैराशान्तरोपाहृतगिरिनिकरैः सेतुमाधाप्य यातः यातून्यामर्त्यदंष्ट्रानखशिखरिषि शिलासालशस्त्रैः स्वसैन्यैः। व्याकुर्वन् सानुजस्त्वं समरभुवि परं विक्रमं शक्रजेत्रा वेगान्नागास्त्रबद्धः पथगपतिगरुन्मारुतैर्मोचितो भूः। सौमित्रिस्त्वत्र शक्तिप्रहृतिगलदसुर्वातजानीतशैलघ्राणात् प्राणानुपेतो व्यकृणुत कुसृतिश्लाघिनं मेघनादम्। मायाक्षोभेषु वै भीषणवचनहृतस्तम्भनः कुम्भकर्णं सम्प्राप्तं कम्पितोर्वीतलमखिलचमूभक्षिणं यक्षिणोस्त्वम्। गृह्णन् जम्भारिसम्प्रेषितरथकवचौ रावणेनाभियुध्यन् ब्रह्मास्त्रेणास्य बिन्धन् गलदधिमबलामग्निशुद्धां प्रगृह्णन्। देवश्रेणीवरो जीवितसमरमृतैरक्षतैर्वृक्षसङ्घैः लङ्काभर्त्रा च साकं निजनगरमघासप्रियः पुष्पकेण। प्रीतो दिव्याभिषेकैर्युतसमधिकान् वत्सरान् पर्यरंसि मैथिल्यां पापवाचा शिव शिव किल तां गर्भिणीमभ्यहासीः। शत्रुघ्नेनार्धयित्वा लवणनिशिचरं प्रार्थयशूद्रपाशं तावद्वाल्मीकिगेहे कृतवसतिरूपा सूतसीतासुतौ ते। वाल्मीकेस्त्वत्सुतोद्गापितमधुरकृतेराज्ञया यज्ञवाटे। सीतां त्वय्याप्तुकामे क्षितिमविशदसौ त्वं च कालार्थितो भूः। हेतोः सौमित्रिघाती स्वयमथ सरयूमग्निनिःशेषभृत्यैः साकं नाकं प्रयातो निजपदमगमो देव वैकुण्ठमाद्यम्। सोऽयं मर्त्यावतारस्तव खलु नियतं मर्त्यशिक्षार्थमेवं विश्लेषार्थिनिरागस्त्यजनमपि भवेत्कामधर्मातिसक्त्या। नो चेत्स्वात्मानुभूतेः क्व नु तव मनसो विक्रियाचक्रपाणे सत्त्वं सत्त्वैकमूर्ते पवनपुरपते व्याधुनुव्याधितापान्। इति श्रीमन्नारायणीये श्रीरामावतारं नाम 35तमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते।